इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य जूनागढे राष्ट्रिय वन्यजीव मण्डलस्य सप्तमोपवेशनस्य अध्यक्षतां कृतवान्। एशियाई सिंहानां च संरक्षणे आदिवासी समुदायानां महिलानां च भूमिकां प्रशंसितवान्। केन्द्रीय सहकारिता मन्त्री अमितशाहः उक्तवान् यत् दुग्धोत्पादक्षेत्रस्य ग्रामीणविकासस्य समृद्धौ महत्वपूर्णं योगदानम् अस्तीति। महिलासु वित्तीय जागरूकता विगतवर्षापेक्षया 42% यावत् संवर्धिता इति सूचितं नीत्यायोगस्य प्रकाशित प्रतिवेदनेन। निर्देशकस्य शॉन बेकर इत्येतस्य रतिहास्यनाटकः एनोरा इत्याख्यः सर्वश्रेष्ठ चलच्चित्रं, सर्वश्रेष्ठ निर्देशकं, सर्वश्रेष्ठाभिनेत्रीं समेत्य 5 ऑस्कर इति पुरस्कारं विजितवान्। अपि च कृष्णा जयशंकरः इण्डोर शॉटपुट प्रतिस्पर्धायां 16 परिमीटर मितस्य लक्ष्यम् अतिक्रम्य प्रथमा भारतीया महिला जाता। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य विश्व वन्यजीव संरक्षण दिवसावसरे जूनागढ़ जनपदस्य सासनगिर क्षेत्रे राष्ट्रिय वन्यजीव मण्डलस्य सप्तमोपवेशनस्य अध्यक्षतां कृतवान्। उपवेशने एतस्मिन् पर्यावरणमन्त्री भूपेन्द्र यादवः, विभिन्न राज्यानां सदस्याः तथा च एतस्मिन् क्षेत्रे कार्यरतानां सर्वकारीयेतर संघटनानां प्रतिनिधयः, विविध राज्यानां सचिवाः सहभागं कृतवन्तः। मण्डलस्य अस्य उपवेशने वन्यजीव संरक्षण प्रबन्धनयोः सम्बन्धेषु प्रकरणेषु चर्चा समनुष्ठिता। ध्यातव्यमस्ति यत् मण्डलमिदं वन्यजीवानां वनानां च संरक्षणं विकासं च वर्धयितुं कार्यं सम्पादयति। तथा च अस्य अध्यक्षः प्रधानमन्त्री वर्तते। एकस्मिन् सामाजिक सन्देशपटले प्रधानमन्त्री प्रोक्तवान् यत् गिर क्षेत्रस्य अरण्येषु कृतप्रयासैः एशियाई सिंहानां संख्यायां निरन्तरं वृद्धिः समंकिता। अपि च एतेषाम् एशियाई सिंहानां संरक्षणे आदिवासी समुदायानां महिलानां च भूमिकां प्रशंसितवान्। उपवेशनादौ प्रधानमन्त्री श्रीमोदी वन्यजीव प्रबन्धनस्य समर्थनाय पारम्परिक ज्ञानस्य AI इत्येतस्य च अधिकाधिकोपयोगाय आह्वानं कृतवान्। असौ बिज़ैक्-एन् इत्यनेन भारतीय वन सर्वेक्षणेन च सहयोगं कृत्वा वनस्य अग्नये वन्यजीव संघर्ष प्रवर्धनाय च कृत्रिम बुद्धिमत्ता भूस्थानिक मानचित्रणयोः उपयोगाय बलं प्रदत्तवान्। अत्रावधौ प्रधानमन्त्री देशे कृतस्य प्रथमस्य नदी डॉल्फिन इत्येतस्य मूल्यांकनस्य प्रतिवेदनं प्रख्यापितवान्, यस्मिन् प्रतिवेदने आहत्य 27,300,600 डॉल्फिन इति मत्स्याः सन्ति इति अनुमानितम्। केन्द्रीय सहकारिता मन्त्री अमितशाहः उक्तवान् यत् दुग्धोत्पादक्षेत्रं न केवलं देशस्य विकासे योगदानं ददाति, अपितु ग्रामीणविकासस्य लघुकृषकाणां च समृद्धौ अपि महत्वपूर्णं योगदानं ददाति। नवदिल्ल्यां दुग्धोत्पादनक्षेत्रे सुस्थिरता सम्भाव्यक्षेत्रयोः कार्यशालायाः उद्घाटनं कुर्वन् श्रीशाहः कथितवान् यत् दुग्धोत्पादक्षेत्रं देशस्य पोषणस्यापि परिपालनं करोतीति। ग्रामीण विकास और भूमिहीन किसान और छोटे किसानों को समृद्ध बनाने में भी इसकी बहुत बड़ा योगदान है। एक और तो ये हमारे देश के पोषण की भी चिंता करता है, देश को दुनिया में 1 नंबर का दूध उत्पादक भी बनाने में, गौरव दिलाने में इसका योगदान है। और कृषि के अलावे इतर इनकम जो किसान के लिए बहुत जरूरी है, इसके लिए डेयरी सेक्टर बहुत महत्वपूर्ण है। सहकारिता मन्त्रिणा अत्रावधौ प्रतिपादितं यत् श्वेतक्रान्ति द्वितीय इत्येतस्मै दुग्धोत्पादक्षेत्रे सुस्थिरता महत्वपूर्णा वर्तते। श्रीशाहेन देशस्य 80% जनपदेषु दुग्धोत्पाद संघस्य निर्माणाय बलम् अपि प्रदत्तम्। सहकार से शक्ति, सहकार से सहयोग और सहकार से समृद्धि, ये तीनों सूत्रों को हम चरितार्थ करने के लिए काफी कुछ आगे बढ़ चुके हैं। और आप सभी जानते हैं सहकारिता का उद्देश्य
प्रॉफिट तो है ही, परंतु इसके साथ पीपल फर्स्ट का भी हमारा उद्देश्य है। कार्यशालायाम् एतस्यां पर्यावरणेन सह आर्थिकविकासं सुनिश्चेतुं दुग्धोत्पादनक्षेत्रं संवर्धनोद्देशेन च सहकारितामन्त्रालयस्य पशुपालन दुग्धोत्पाद मत्स्यपालन मन्त्रालयस्य च नीतिषु उपक्रमेषु च ध्यानं प्रदास्यते। अस्मिन्नवसरे केन्द्रीय मत्स्यपालन पशुपालन दुग्धोत्पाद मन्त्री श्री राजीव रंजन सिंहः उक्तवान् यत् विगत 10 वर्षेषु देशे दुग्धोत्पादने 63% वृद्धिः समंकिता। कार्यशालावधौ नैकेषु राज्येषु जैविकेन्धन संयन्त्रस्य स्थापनाय अपि सहमतिपत्राणि हस्ताक्षरितानि। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। रक्षामन्त्री राजनाथ सिंहः पुनरावर्तितवान् यत् भारतम् आगामिनोः 2 वर्षयोः विश्वस्य 3या बृहत्तमार्थव्यवस्था भवेदिति। असौ कथितवान् यत् साम्प्रतं भारतं विश्वस्य 5मी बृहत्तमार्थव्यवस्था जाता। असौ अद्य नवदिल्ल्यां सशस्त्र सैन्यध्वज दिवसम् आलक्ष्य सम्बोधितवान् यत् देशस्य आर्थिक विकासे सार्वजनिकेतर क्षेत्रयोः महत्वपूर्ण भूमिका दृश्यते। वह देश और तेजी से आगे जाता है, अर्थव्यवस्था की उन ऊंचाइयों को हासिल करता है जिसमें कि प्राइवेट सेक्टर अपना मेजर रोल प्ले करते हैं। प्राइवेट सेक्टर का कंट्रीब्यूशन भी तेजी से बढ़ता जा रहा है। उसे देखते हुए इस सच्चाई को नकारा नहीं जा सकता है कि 2027 आते आते भारत दुनिया की टॉप 3 कंट्रीज में आकर खड़ा हो जाएगा। रक्षामन्त्रिणा प्रोदीरितं यत् भारतस्य प्रतिजनम् आयः नैरन्तर्येण वर्धमानो भवति इति, यो हि देशस्य समग्रार्थिक वृद्धिं प्रदर्शयति। अमुना भारतीय सैनिकानाम् अप्रतिम समर्पणस्य प्रशंसा कृता, अपि च देशस्य सीमा सुरक्षायां रक्षायाः प्रथमा पंक्तिः इत्येतस्य रूपेण तेषां भूमिका च श्लाघिता। एकस्मिन् महत्वपूर्णे निर्णये सर्वोच्चन्यायालयेन अद्य कथितं यत् दृष्टिबाधित दिव्याङ्गजनाः न्यायिकसेवासु वृत्त्यवसरैः वञ्चिताः नैव भवितुं शक्नुवन्ति। अद्य निर्णयम् अमुं श्रावयन् न्यायमूर्तिः आर महादेवन इत्येषः अकथयत् यत् दिव्याङ्गजनानां न्यायिकसेवानां नियुक्तिषु कोऽपि भेदभावः न भवेदिति, अपि च सर्वसमावेशक संरचनां सुनिश्चेतुं राज्यैः तेभ्यः सकारात्मक कार्यम् अवश्यं प्रदातव्यम्। न्यायमूर्तिन्योः JB पारदीवाला आर महादेवन इत्यनयोः एकेन पीठेन विगतवर्षे दिसम्बरमासे केषुचित् राज्येषु न्यायिकसेवासु एतादृशानाम् अभ्यर्थीनां कृते आरक्षणं नैव प्रदीयमाने प्रकरणे स्वतः एव संज्ञानं समेत्य 6 याचिकासु निर्णयः सुरक्षितः कृतः आसीत्। सर्वोच्चन्यायालयेन मध्यप्रदेश न्यायिकसेवानियमस्य 94/1990 एकं प्रावधानं निरस्तीकृतम् यद्धि राज्ये न्यायिकसेवायाः दृष्टिबाधिताः अल्पदृष्टियुताः अभ्यर्थिनः अवरोधयति, अपि च मौलिक समानतायाः सुनिश्चितस्य महत्त्वमपि रेखाङ्कयति। जम्मू कश्मीर राज्ये कश्मीरोपत्यकायाः अधिकांशेषु निम्नवर्तीषु क्षेत्रेषु पर्वतीय क्षेत्रेषु च प्रातः कालादेव वृष्टिः हिमपातः च जायेते। श्रीनगरे अपि प्रातः कालादेव अल्पवृष्टिः जायते। उत्तर कश्मीरस्य कुपवाड़ा बांदीपोरा जनपदयोः अधिकेषु क्षेत्रेषु हिमपातः जातः। क्षेत्रे प्रचण्ड हिमपातेन गुरेज बांदीपोरा मार्गः वाहनानाम् आवागमनाय निरुद्धः कृतः। दक्षिण कश्मीरस्य शोपिया जनपदे निम्नवर्ती क्षेत्रेषु वृष्टेः पर्वतीय क्षेत्रेषु हिमपातस्य च अनन्तरं तापमाने अपचितिः जाता। भारतस्य कृष्णा जयशंकर इत्येषा न्यू मैक्सिको नगरे अस्य वर्षस्य माउंटेन वेस्ट इण्डोर ट्रैक एण्ड फील्ड चैम्पियनशिप इत्येतस्यां प्रतिस्पर्धायां इण्डोर शॉटपुट इत्येतस्यां क्रीडायां 16 मीटर परिमितस्य लक्ष्यम् अतिक्रम्य प्रथमा भारतीया महिला जाता। इति वार्ताः।